अथ नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्य सुसुखं कर्तुमव्ययम्। अश्रद्धाना पुरुषा धर्मस्यास्य परन्तप अप्राप्यमानि वर्तन्ते मृत्यु संसारवर्मणि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिनां मस्तानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावन। यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामिवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मान्तानि कर्माणि निबध्यन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिं सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मामूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतस राक्षसी मांसुरीं चैव प्रकृतिं मोहिनीं श्रुता। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रित भजन्तनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मा यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुर्हं यज्ञं स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यं महमग्निरहं हुतम्। पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्र ओंकारं रुक्साम यजोरेव च। गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृत प्रभव प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युसृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्यमान् सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रयी धर्ममनोप्रपन्ना गतागतं कामकामा लभन्ते। अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहम्। एप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त विधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चवन्ति ते। यान्ति देववृता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेजा यान्ति मध्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयश्चति तदहं भक्त्यप्रहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्यपस्यसि कौन्तेय तत्कुरुष्व मदार्पणम्। शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि। समोऽहं सर्वभूतेषु न मे दोषोऽस्ति न प्रिय ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। अपि चेत् सुदुराचारो
भजन्ते मामनन्यभाक् साधुरेव स मन्तव्य समव्यवसितो हि स। क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिर्निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति। माहि पार्थव्यपाश्रित्य एपि स्युः पापयोनय स्त्रियो वैशास्तथा शूद्र स्तेऽपि यान्ति पराङ्गतिम्। किं पुनर्ब्राह्मणा पुण्या भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकं मिमं प्राप्य भजस्व माम्। मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैशसि युक्तैवम् आत्मानं मत्परायण। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम 9मोऽध्यायः।